प्राचार्याणां మీకు ఎక్కువ స్మిత్రో అవుతుంది ಹದಿನೈದು गुरुभ्यः तद्गुरुभ्यश्च नमो वाकमधीमहे वृणीमहे च तत्राद्यौ दम्पती जगतां प्रति प्राचार्य महाभागानां कृते मम धन्यवादाः। अत्यन्तं साररूपेण मम विषये मिथ्याविशेषणानि तैः उक्तानि बहुप्रीत्या सर्वेभ्यः नमस्काराः। प्रामाण्यं स्वतो गृह्यते उत्पद्यते च इति मीमांसकानां मतं। प्रामाण्यं स्वतः गृह्यते, परतः गृह्यते, स्वतः परतः उत्पद्यते इति नैयायिकानां मतं। प्रथमतः किञ्चिदहम् उपोद्घातरूपेण वदामि। प्रामाण्यम् उत्पद्यते स्वतः इति प्रयोगः असाधुः। प्रामाण्यं तावत् कश्चन धर्मः, सः न उत्पद्यते। प्रमा स्वतः उत्पद्यते, प्रमा परतः उत्पद्यते इति प्रयोगः कर्तव्यः। तथैव प्रमा स्वतः ज्ञायते इति व्यवहारः कर्तव्यो वा न। प्रमात्वं स्वतो गृह्यते, प्रमात्वं परतो गृह्यते इति व्यवहारः कर्तव्यः। प्रमात्वं न स्वतो ग्राह्यं संशयानुपपत्तितः इति कारिका वर्तते। तस्याः कारिकायाः अर्थवर्णनकाले प्रमा परतः उत्पद्यते इति पक्षः न विवक्षितः। प्रमात्वं परतः गृह्यते इति पक्षः एव विवरणीयतया विवक्षितः। किं नाम प्रमात्वं परतो गृह्यते इति? प्रथमतः प्रमात्वं नाम किम् इति पश्यामः। प्रमात्वं नाम यथार्थत्वं, सुलभतया तद्वति तत्प्रकारकत्वं। येन विशेषणेन सह पदार्थः गृह्यते तद्विशेषण विशिष्टे वस्तुनि तद्विशेषणवत्तया यत् ज्ञानं तत् ज्ञानं यथार्थम् इति उच्यते। नाम विशेष्ये अवर्तमानः यः धर्मः, पुनः वदामि, विशेष्ये अवर्तमानो यो धर्मः सः ज्ञाने प्रकारः न भवेत्। अत एव मणिकारैः विशेष्य आवृत्ति धर्म अप्रकारकत्वं प्रमात्वम् इत्यपि किञ्चित् लक्षणम् उक्तम्। रजतम् इदं रजततया ज्ञायते। रजतम् इदं रजतं रजततया ज्ञायते इति मन्यताम्। इदं रजतम् इति ज्ञानं भवति। तद् ज्ञानं यथार्थम्। इदं नाम पुरोवृत्तिपदार्थः। पुरोवृत्तिपदार्थे रजतत्वम् अस्ति। रजतत्वमति विशेष्ये इदमर्थे रजतत्वं प्रकारतया भाति इत्यतः इदं ज्ञानं यथार्थम्। शुक्तौ इदं रजतम् इति ज्ञानं भवति चेत् तत् अयथार्थम्। तत्र रजतत्वं नास्ति पुरोवर्तिनि शुक्तिशकले। रजतत्व अभाववति रजतत्वं तत्र प्रकारः भवति ज्ञाने। अतः इदं ज्ञानम्
अयथार्थज्ञानम् इत्युच्यते। तत्र मीमांसकाः एवं वदन्ति, प्रमात्वं नाम तद्वदि तत्प्रकारकत्वम् इति मन्यताम्, अर्थतथात्वम् इति मीमांसकाः वदन्ति। सुलभतया वयम् एवं स्वीकुर्मः, तद्वदि तत्प्रकारकत्वं तर्कसङ्ग्रहे तथैव अस्ति। इदं प्रमात्वं स्वतो ग्राह्यम् इति मीमांसकानां मतं। स्वतो ग्राह्यम् इत्यस्य कोऽर्थः? सामान्यतः कश्चन अर्थः भवति। अनन्तरं मीमांसकानां मते, मीमांसकानां पक्षे तत्र मतत्रयं भवति। ते कथम् इदं स्वतस्त्वं ब्रुवन्ति इति अनन्तरं पश्यामः। प्रथमतः प्रमात्वं स्वतो गृह्यते इत्यत्र स्वतः इत्यस्य कोऽर्थः? स्वतः इत्यत्र स्व इति पदम् अतः तस्य प्रत्ययः अस्ति इत्यादिकं मास्तु। स्वस्मात् इत्यर्थः, स्वकीयात् इत्यर्थः। स्वमज्ञातिधनाख्यायां सूत्रमपि अस्ति। तत्र स्वशब्दः आत्मपरः, आत्मीयपरः च। प्रकृते आत्मपरो वा भवतु, आत्मीयपरो वा भवतु स्वशब्दः। स्वतस्त्वं नाम किं? सुलभतया एवम् उच्यते, ज्ञानं ज्ञानं येन ज्ञानेन विषयीक्रियते, ज्ञानं येन ज्ञानेन विषयीक्रियते, तत् ज्ञानं तस्मिन् ज्ञाने अप्रमात्वं न विषयीकरोति चेत् अवश्यं ज्ञाने वर्तमानं प्रमात्वं विषयीकरोति। तदेव स्वतन्त्रं। सुलभतया एवं वक्तव्यं, ज्ञानं येन ज्ञानेन गृह्यते, तेन ज्ञानेन अस्मिन् ज्ञाने वर्तमानं प्रमात्वम् अपि गृह्यते, यथा ज्ञानत्वं गृह्यते। ज्ञानत्वं ज्ञानेन सह गृह्यते। तद्वत् ज्ञानेन वर्तमानं प्रमात्वमपि ज्ञानविषयकज्ञानेन गृह्यते। इदमेव स्वतो ग्राह्यते। तत्र दलप्रयोजनादिकं सर्वेपि विचाराः भवन्ति चेदपि स्वतस्त्वं नाम किमिति चेत् ज्ञानं येन ज्ञानेन गृह्यते, तेन ज्ञानेन यथा ज्ञाने वर्तमानं ज्ञानत्वं गृह्यते, तद्वत् प्रमात्वमपि गृह्यते। प्रमात्वमपि गृह्यते। तत्र किञ्चित् योजनीयम्। अस्मिन् ज्ञाने अप्रमात्वम् अस्ति इति मन्यताम्। अस्ति वा अथवा अप्रमात्वम् अस्ति इति वा अन्येन ज्ञानेन गृह्यते चेत् अन्यत् ज्ञानम् इदं ज्ञानं विषयीकरोत्येव, परन्तु प्रमात्वं न विषयीकरोति। तद् कण्डिशन् भवति। ज्ञानं येन ज्ञानेन विषयीक्रियते, तद् ज्ञानं ज्ञाने गृह्यमाणे तद्गतं ज्ञानत्वम् इव, तद्गतं प्रमात्वमपि विषयीकरोति। कण्डिशन् किं भवति? तस्मिन् ज्ञाने अप्रमात्वं न विषयीकुर्यात्। इदमेव स्वतो ग्राह्यम्। तत्र तु ज्ञानं येन ज्ञानेन गृह्यते, तेन ज्ञानेन सह तद्गतं प्रमात्वमपि गृह्यते इति वदामः किल। तदानीं किं भवति? अहम् अत्यन्तं सरलतया वदामि। अत्र एते सर्वे विद्वांसः सन्ति। बहु बोर् भवति वा? बोर् एवमेव वक्तव्यं किल। तत्र ज्ञानं गृह्यते चेत् तद्गतप्रमात्वमपि गृह्यते इति। परन्तु तत्र काचन व्याप्तिः, नियमः लब्धः। ज्ञानं गृह्यते चेत् अवश्यं प्रमात्वमपि गृह्यते इति नियमो लब्धः। नैयायिकानामपि ज्ञानं गृह्यते चेदेव प्रमात्वं गृह्यते। नैयायिकमतेपि ज्ञानं गृह्यते चेदेव प्रमात्वं गृह्यते। तेषां मतेपि तथैव। तर्हि नैयायिकमतस्य अस्य को विशेषः?
अयं नियमः तेषां मते नास्ति। ज्ञानं विना ज्ञानगतं प्रमात्वं ग्रहीतुं न शक्यते। सत्यं किल? इदं ज्ञानं प्रमा इति ग्रहणकाले अयं देवदत्तः दुष्टः इति दुष्टत्वं वक्तव्यं चेत् देवदत्तः ज्ञातव्यः किल? अतः ज्ञानं गृह्यते चेदेव ज्ञानगतप्रमात्वमपि गृह्यते। एवं किल? तर्हि नैयायिकमते को विशेषः? नैयायिकमते नियमः नास्ति। ज्ञानं गृह्यते चेत् ज्ञाने विद्यमानं प्रमात्वम् अपि गृह्यते इति नियमः नैयायिकमते नास्ति। मीमांसकानां मते वर्तते। तत्र तु तत्र सामान्यतः दर्शनेषु मतभेदाः सन्ति। प्रमात्वम् अप्रमात्वं तत्र उभयं स्वतः इति सांख्याः श्लोकः वर्तते। प्रमात्वम् अप्रमात्वं च स्वतः एव गृह्यते इति सांख्यमते। प्रमात्वं परतो गृह्यते, स्वतः अप्रमात्वं गृह्यते इति बौद्धमतमस्ति। मीमांसकाः अत्र पूर्वपक्षिणः प्रमात्वं स्वतो गृह्यते, अप्रमात्वं तु परतो गृह्यते। परतो गृह्यते इत्यस्य कोऽर्थः इदानीं ज्ञातं किल? प्रमात्वं स्वतो गृह्यते इत्यस्य अर्थः मया उक्तः। परतो गृह्यते इत्यस्य कोऽर्थः? ज्ञानं गृह्यते चेत्, ज्ञानं विषयीक्रियते चेत् अन्येन ज्ञानेन तद्गतं प्रमात्वं न विषयीक्रियते। नियमो नास्ति। तद्गतम् इति नैयायिकमतं। तद्गतं प्रमात्वं विषयीक्रियते इति नियमः नास्ति नैयायिकमतं किल? अप्रमात्वविषये किं भवति? मीमांसकमते यत् ज्ञानं गृह्यते चेत् प्रमात्वसहितमेव गृह्यते। मीमांसकमते कदाचित् अयं किं चिन्तयति, मम जातम् इदं ज्ञानं दोषजन्यं दुष्टकरणजन्यम् इति कदाचित् अयम् अवगच्छति। मम चक्षुषी दोषः अस्ति, अन्यत्र दोषः इति यदा जानाति तदानीम् अस्य ज्ञानं यद् भवति तत् ज्ञानं अप्रमा इति अनेन ज्ञायते। मम ज्ञानम् अप्रमा इति सुलभतया तैः एवमेव उच्यते। दोषजन्यत्वज्ञाने सति अप्रमात्वनिश्चयः भवति इति उच्यते। अनुमानेनापि तत् गृह्यते अप्रमात्वम् इति। परन्तु एतत् सर्वम् अनन्तरं भवति। ज्ञाने गृह्यमाने प्रथमतः ज्ञाने वर्तमानं प्रमात्वमेव गृह्यते। अप्रमात्वं ग्राह्यं चेत् अन्यः उपायः समाश्रयणीयः इति तु कस्य मतं? मीमांसकानां मतं। नैयायिकास्तु प्रमात्वं वा अप्रमात्वं वा परत एव गृह्यते इति वदन्ति। कथम् इति चेत् नैयायिकानां मतं किम् अस्ति? नैयायिकानां मतम् एवमस्ति। प्रथमतः ज्ञानं जन्यते। ज्ञानम् अन्येन ज्ञानेन गृह्यते। तस्य ज्ञानस्य प्रत्यक्षस्थले तस्य ज्ञानस्य अनुव्यवसायः इति नाम अयम् अनुव्यवसायः प्रत्यक्षरूपः भवति। अयम् अनुव्यवसायः प्रत्यक्षरूपः भवति। भवतः प्रत्यक्षं भवतु, अनुमितिर्वा भवतु, उपमितिर्वा भवतु, शाब्दबोधो वा भवतु, अनुव्यवसायस्तु प्रत्यक्षरूपः भवति। साक्षात् करोमि, अनुविनोमि, उपमिनोमि, शाब्दयामि इति अनुव्यवसायस्य आकारः भवतु। इदानीं पश्यामः, अनुव्यवसायेन व्यवसायात्मकं ज्ञानं गृह्यते। व्यवसायात्मकं ज्ञानं गृह्यते चेदपि, अनुव्यवसायेन व्यवसायात्मकं ज्ञानं गृह्यते चेदपि ज्ञाननिष्ठं प्रमात्वं न गृह्यते। आशंका भवति, अनुव्यवसायेन व्यवसायः गृह्यते चेत् व्यवसायः नाम प्रथमप्रत्यक्षं। व्यवसाये वर्तमानं प्रमात्वं कुतो न गृह्यते? अथवा
कुतः गृह्यते इति प्रश्नः प्रथमतः अयं प्रश्नः तत्र गृह्यताम् इति प्रश्ने सति किल न गृह्यते इति वक्तव्यं गृह्यताम् इति प्रश्नः कथं भवति इति चेत् ज्ञानं तावत् विषयनिरूप्यं भवति ज्ञानं हि विषयनिरूप्यं भवति अर्थेनैव विशेषो हि निराकारतया धियाम् क्रियैव विशेषो हि व्यवहारेषु कर्मणाम् इति द्वितीयार्थम् अर्थेनैव विशेषो हि निराकारतया धियाम् इत्यस्ति किल अर्थेनैव इति तृतीयायाः अभेदः अर्थः क्रियैव विशेषो हि व्यवहारेषु कर्मणां व्यवहारः भवति व्यवहारः नाम कायिकव्यवहारः यः कोऽपि व्यवहारः व्यवहारेण कर्मणि क्रियया कश्चन विशेषः न आधीयते क्रियया अस्माकं शरीरनिष्ठेन कर्मसु कर्म नाम क्रियाजन्यफलाश्रयः इति वदामः किल तत्र तु कोऽपि विशेषः नाधीयते क्रियया विशेषः इति तत्र अर्थेनैव इत्यस्ति किल अर्थेन इत्यस्य तृतीयाया अर्थः अभेदः अर्थ एव विशेषः अर्थेन ज्ञाने कश्चन अतिशयः न आधीयते कश्चन अतिशयः न उत्पद्यते इति भवतु इदानीं व्यवसायः ज्ञानविशेषः स च विषयविशिष्टः एव भवति लोके कुत्रापि अयं ज्ञानी इत्युच्यते वा न अयं घटं जानाति अयं पटं जानाति इत्येव व्यवहारः वर्तते ज्ञानी इति व्यवहारः भवति चेत् तस्य लक्षणया अन्यः अर्थः आत्मानं जानाति इति अर्थः भवति सामान्यतः जानाति इत्युक्तौ किं जानाति इत्येव प्रश्नः भवति ज्ञानं विषयनिरूप्यं भवति तथा च यदा अनुव्यवसायेन व्यवसायः गृह्यते व्यवसायस्तु शुद्धः ग्रहीतुं न शक्यते विषयविशिष्टः एव गृह्यते तर्हि विषयविशिष्टः व्यवसायः यदा गृह्यते तत्र विषयविशिष्टत्वम् इति प्रमात्वं कुतो न गृह्यते अयमेव पृष्ठ अभिप्रायः अनुव्यवसाय व्यवसायः गृह्यते चेत् विषयविशिष्टः व्यवसायः एव गृह्यते तत्र विषयविशिष्टत्वमेव यथार्थत्वं विषयविशिष्टत्वमेव प्रमात्वं किं नाम विषयविशिष्टत्वं तद्वति तत्प्रकारकत्वं कश्चन विशेष्यो भवति स च विशेष्यः विशेषणवान् भवति कश्चन प्रकारः भवति इदं च ज्ञानं किञ्चित् प्रकारकं भवति किञ्चित् विशेष्यकं भवति स च विशेष्यः तत्प्रकाररूपधर्मवान् भवति तर्हि एतदपेक्षया अतिरिक्तं किं यथार्थत्वमस्ति एतदपेक्षया अतिरिक्तं किं प्रमात्वमस्ति किं प्रमात्वमस्ति एवञ्च अनुव्यवसायः यदा व्यवसायं विषयीकरोति तदा प्रमात्वं कुतो न विषयीकरोति इति प्रश्नः अत्र मया कदापि ज्ञानं गृह्णाति इति प्रयोगः न कृतः अहम् अवधानेन तथा करोमि ज्ञानं गृह्णाति इति प्रयोगः असाधु ज्ञानं विषयीकरोति इत्येव प्रयोगः कर्तव्यः ज्ञानं गृह्णाति इति प्रयोगः ग्रन्थेषु वर्तते प्राचीनग्रन्थेषु परन्तु प्राचीनग्रन्थेषु एव ज्ञानं गृह्णाति इति प्रयोगः न कर्तव्यः इत्यपि उदयनाचार्यैः उक्तं ज्ञानं गृह्णाति इत्यस्य कोऽर्थः ज्ञानग्रहः ज्ञानविषयकग्रहः ज्ञानं विषयं गृह्णाति इति प्रयोगः नास्ति ज्ञानं विषयं विषयीकरोति अत्र प्रसङ्गात् उक्तं मया विषयः इदानीं प्रकृतम् अनुसरामः नैयायिकाः किं वदन्ति ज्ञानम् अन्येन ज्ञानेन विषयीक्रियते चेत् अवश्यं ज्ञाने वर्तमानं प्रमात्वं विषयीकर्तव्यम् इति निर्बन्धः नास्ति कथं प्रथमतः मम ज्ञानं भवति अत्र जलम् अस्ति सर्वैः जलम् उदाहरणमेव
जलमे उदाहरणरूपेण दत्तमस्ति। इदं जलम् इति मम ज्ञानं जातं। तदनन्तरम् इदं जलज्ञानं प्रमा इति प्रमात्वविषयकं ज्ञानान्तरं जायते। तत् कथं जायते इति चेत् जलज्ञाने जाते सः जलग्रहणार्थं प्रवर्तते, जलोपादानार्थं प्रवर्तते। तत्र ज्ञाने जाते कदाचित् जहाति, कदाचित् उत्पादत्ते, कदाचित् उपेक्षते। अयं तु ग्रहणार्थं प्रयतते। जलं लब्धं तदानीं किं करोति? मम जलज्ञानं प्रमा सफलप्रवृत्तिजनकत्वात् इति अनुमानेन। तत्र इदं तु अनुमानं केवलं व्यतिरेक्यनुमानम् इत्युक्तम्। अनेन अनुमानेन जलज्ञानस्य प्रमात्वम् अयं जानाति। एवञ्च अनुमानेनैव प्रमात्वम् अवगम्यते। ज्ञानविषयकं सर्वं ज्ञानं प्रमात्वं विषयीकरोति इति निर्बन्धः नास्ति इति एतेषाम् अभिप्रायः। अत्र संवादिप्रवृत्तिजनकत्वात् इत्यपि पाठः वर्तते, सफल इत्यपि पाठः। तत्र वस्तुतः संवादिप्रवृत्तिर्नाम सफलप्रवृत्तिः इत्येव अर्थः। परन्तु प्राचीनग्रन्थेषु संवादित्वं सफलत्वं च पृथक्तया लिखितं। तैः एवम् उक्तमस्ति, संवादात् सफलत्वाच्च इति लिखितमस्ति प्राचीनग्रन्थेषु। संवादित्वं नाम आप्तेन संवादः। इदं ज्ञानं प्रमा संवादात्। कश्चन आप्तः वदति, मयापि दृष्टं भो तत्र जलमस्ति इति वदति किल, अयं संवादः। प्रवृत्तौ साफल्यादपि ज्ञानं यथार्थम् इति अस्माभिः अनुमीयते। इति नैयायिकानां मतम्। अत्र मीमांसकाः त्रयः सन्ति इत्यादिकं तु दीपिकायां वर्तते। मीमांसकाः त्रयः, भाट्टाः, मुरारिमिश्राः, प्राभाकरः। क्रमः अयं वर्तते, प्रथमतः प्राभाकरमतं। ते तु ज्ञानं स्वप्रकाशम् इति मन्वते। स्वस्मादेव, मया पूर्वं किमुक्तं, स्वतः इत्यत्र स्वशब्दः आत्मपरः इत्युक्तं किल। स्वस्मादेव ज्ञानं स्वमेव विषयीकरोति। तत्र स्वयं प्रकाशत्वं नाम स्वविषयकज्ञानत्वं, स्वविषयकत्वं, ज्ञानस्य स्वविषयकत्वं स्वीक्रियते। तत्र केचन पृच्छेयुः, विषयविषयीभावश्चेत् भेदः अपेक्षितः किल इति। तैः तथा न स्वीक्रियते। विषयीभावश्चेत् भेदः अवश्यं भवेत् इति निर्बन्धः नास्ति। अतः ते किं वदन्ति, स्वविषयकत्वं स्वस्य अस्ति इति वदन्ति। स्वविषयकत्वं स्वस्य ज्ञानं यदा स्वं विषयीकरोति तदानीं स्वगतं प्रमात्वमपि विषयीकरोति इति प्राभाकरमतम्। इदं तेषां स्वतस्त्ववादः। अयं तेषां स्वतस्त्ववादः। मुरारिमिश्राः ते तु इदानीं ग्रन्थतः न लभ्यन्ते। मुरारिमिश्राः वदन्ति, अनुव्यवसायेन ज्ञानगतं प्रमात्वं दृश्यते। प्रथमतः ज्ञानं जायते, तदनन्तरम् इदं रजतत्वेन जानामि इति अनुव्यवसायः वर्तते। इदं पुरोवृत्तिपदार्थं रजतत्वेन जानामि इति अनुव्यवसायः वर्तते। अनेन अनुव्यवसायेन तद्वति तत्प्रकारकत्वरूपं रजतत्ववति रजतत्वप्रकारकत्वरूपं प्रमाणं उच्यते इति मुरारिमिश्राणां मतम्। केऽपि न दृश्यते, मणिकारैः
एके आसन् न दृश्यते अङ्गत्वनिवृत्तिः अस्ति अङ्गत्वनिवृत्तिः नवीनं अनन्तरं भाट्टानां मतं प्रसिद्धं मतमस्ति भाट्टाः किं वदन्ति ज्ञानेन भाट्टमतेपि पक्षद्वयं शास्त्रदीपिकायां कृतं वर्तते ज्ञानस्य विषयेण साकं कश्चन सम्बन्धः वर्तते व्याप्तृव्याप्यत्वलक्षणं कश्चन सम्बन्धः वक्तव्यः इति प्रथमतः उक्त्वा तदनन्तरं तत्र उक्तमस्ति ज्ञानेन विषये कश्चन अतिशयः जन्यते तस्य किं नाम ज्ञातता प्रकटता एतादृश शब्दः वर्तते ज्ञातता प्रकटता प्रकाशः शब्दाः तत्र प्रयुज्यन्ते प्रथमतः ज्ञानं जायते ज्ञानेन विषये कश्चन अतिशयः जायते आधीयमानः अतिशयः ज्ञातता इति नाम ज्ञातता इति नामकरणं कथं कृतम् इति चेत् ज्ञाने जाते तदनन्तरम् अयं व्यवहरति घटो ज्ञातः घटः प्रकाश्यते घटः प्रकटितः इति तु अनन्तरम् अयं व्यपदिश्यते तेन ज्ञानजन्यः ज्ञातताख्यः कश्चन धर्मः विषये भवति इति ज्ञायते विषये भवति जायते इति ज्ञायते तया ज्ञाततया ज्ञानम् अनुमीयते अनुमानप्रकार द्वैविध्यं वर्तते एकम् अनुमानम् एवं वर्तते घटः घटत्वप्रकारकज्ञानविषयः घटत्वप्रकारकज्ञाततावत्वा इत्यनुमानं तत्र प्राचीनग्रन्थेषु विषयतायाः अपि सप्रकारकत्वं स्वीकृतं मणिकारैः तथा उपवादनं कृतवन्ति विषयतायाः सप्रकारकत्वं सामान्यतः सप्रकारकत्वं ज्ञाने भवति इच्छायां भवति संस्कारे भवति प्रयत्ने भवति द्वेषे भवति अन्यत्र तु सप्रकारकत्वं तु न भवति परन्तु विषयतायाः सप्रकारकत्वं प्राचीनसिद्धान्ते वर्तते घटत्वप्रकारकज्ञाततावत्वात् इति अनुमानं तत्र उच्यते विषय एवं सविषयके इति न उच्यते विषयतायाः विषयतानिरूपकत्वं स्वीक्रियते सविषयकत्वम् आगतम् अस्तु तत् चिन्ता नास्ति तथा प्रयोगः प्राचीनग्रन्थेषु वर्तते एवं ज्ञाततापि विषयता सदृशी सा इति तत्र भाट्टमते कश्चन बहवः विशेषाः सन्ति तत्र कञ्चन विशेषं वदामि यतः समयः जायते तत्र भाट्टमते घटत्वप्रकारकज्ञाततावत्वादिति अनुमानेन ज्ञानं गृह्यते इत्युक्तं ज्ञानं गृह्यते चेत् ज्ञाने वर्तमानं प्रमात्मोऽपि गृह्यते कथं घटत्वप्रकारक इत्युक्तं किल स एव अंशः यथार्थत्वम् अत एव केचन एवम् अनुमानप्रयोगं कुर्वन्ति तादृशज्ञानजन्य घटत्वप्रकारकज्ञानजन्या घटत्ववद्विशेष्यकघटत्वप्रकारकज्ञानजन्या इयं ज्ञातता घटत्ववद्विशेष्यकघटत्वप्रकारकज्ञानजन्या एवं घटत्वप्रकारकज्ञाततात्वात् इति ज्ञाततापक्षक अनुमानं कुर्वन्ति तेषां मते सुलभं घटत्वप्रकारकघटत्ववद्विशेष्यकज्ञानजन्यत्वं यदि साध्यते ज्ञानं साधितं भवति ज्ञानविशेषणतया प्रमात्वं साधितं भवति इति तत्र तेषां तत्र निर्णयः भवति घटपक्षकप्रयोगे किं भवति घटः घटत्वप्रकारकज्ञानविषयः इति उच्यते किल तुल्यवित्तिवेद्यतया घटविशेषकत्वं घटत्वप्रकारकत्वं च तत्र लभ्यते इति आशयः भवति एते भाट्टाः ज्ञानलक्षणप्रत्यासक्तिमपि स्वीकुर्वन्ति
भाट्टः ज्ञानलक्षणाप्रत्यासक्तिः मणिकारेणैव स्वीकृता, नैयायिकैरेव स्वीकृता, अन्यैः कैरपि न स्वीकृता, परन्तु भाट्टैः स्वीकृता इति तत्र तत्र सन्ति। अयं कश्चन विशेषः, समयान्तरे वदामि। इदानीं पङ्क्तिं पठित्वा अर्थं वर्णयामि, अन्यथा तु समयः गच्छति। एतावान् उपोद्घातः वर्तते। तत्र नैयायिकमते एकः प्रश्नः भवति, मीमांसकमते कश्चन प्रश्नः यः वर्तते तं प्रश्नम् अत्र ग्रन्थकारः वदति संशयानुपपत्तितः इति। प्रमात्वं स्वतोग्राह्यं न भवति, तथा सति संशयः अनुपपन्नस्य संशयस्य उपपत्तिः न भवति। कः संशयः कस्य उपपत्तिः इति चेत् जातुचित् पुरुषः जलज्ञानवान् भवति अनभ्यासदशायां, तत्र इदं जलज्ञानं प्रमावान् वा इति संशयः जायते। सुलभतया वदामि, जलज्ञानं जातं। जलज्ञानं जातं चेत् ज्ञानविषये ज्ञानं जातं, तदनन्तरम् इदं जलज्ञानं प्रमावान् वा इति संशयः भवति। संशयात् पूर्वं जलज्ञानस्य ज्ञानम् अपेक्षितं वा न वा? जलज्ञानस्य ज्ञानं पूर्वम् अपेक्षितं चेत् तर्हि जलज्ञानस्य ज्ञानं जातं, तेन जलज्ञानगतप्रमात्वस्यापि ज्ञानं जातं। तर्हि जलज्ञाने धर्मिणि गृहीते सति तद्गतं प्रमात्वमपि गृहीतम् इति कृत्वा संशयः कथं भवति? प्रमा वा न वा इति संशयः कथं भवति? जलज्ञानस्य ज्ञानं पूर्वं न जातं चेत् धर्मिणः अज्ञाने संशयः कथं भवति? संशये धर्मिज्ञानं कारणं किल? संशये धर्मिज्ञानं धर्मेन्द्रियसन्निकर्षो वा कारणम् इति पूर्वम् उक्तमस्ति मुक्तावल्यां। धर्मिज्ञानं कारणं किल? धर्मिज्ञानाभावे कथं संशयः भवति इत्युक्तं। सारः अयमेव, धर्मिणि गृहीते प्रमात्वं गृहीतं, ततः परं संशयस्य का प्रसक्तिः? धर्मिणि अगृहीते तत्र संशयेव न भवति इति। उपादानं कुर्वन् अत्र मूलपङ्क्तिं त्यजामि चेत् समीचीनं न भवति। तत्र सर्वेषामपि मते तज्ज्ञानविषयकज्ञानेन तज्ज्ञानप्रामाण्यं गृह्यते। विषयनिरूप्यं हि ज्ञानम्, अतो ज्ञानवित्ति वेद्यो विषयः। इदं तु मया उपपादितम् इति मन्ये, तन्मतं दूषयति। यदि ज्ञानस्य प्रामाण्यं स्वतो ग्राह्यं स्यात् तदा अनभ्यासदशापन्नज्ञाने प्रामाण्यसंशयः न स्यात्। अनभ्यासदशापन्नज्ञानम् इत्यस्ति किल? अनभ्यासदशा नाम का? अभ्यासः द्विरावृत्त्यादिकम् अभ्यासः परीक्षा। अभ्यासः नाम द्विरावृत्त्यादिकं। तत्र आवृत्तिः इति शब्दः वर्तते। द्विरावृत्तिरिति शब्दोऽपि अनावश्यकः। आवृत्तिर्नाम द्वितीयवारं भवति चेदेव आवृत्तिः। नास्ति आवृत्तिश्च भ्रमोपि भवति। तत्र स्वारस्यं किम् अस्ति? असकृदुपदेशात् तत्र आवृत्तिरित्येव अस्ति। आवृत्तिः अस्तु, विषयान्तरं गच्छामि। अनभ्यासदशापन्नज्ञानम् इत्यस्ति। किं वदन्ति अनभ्यासदशा नाम का इति चेत् केचन वदन्ति ज्ञानं क्षणद्वयं तिष्ठति, पुनः तदेव ज्ञानं जायते, पुनः तदेव ज्ञानं जायेत, तद् न स्वीकर्तव्यं। प्रथमज्ञानम् अस्ति किल? प्रथमतः ज्ञानं जातम्, अनन्तरं द्वितीयक्षणे तद् ज्ञानं स्थास्यति। द्वितीयक्षणे तद् ज्ञानं स्थास्यति, तस्मिन् समये संशयः भवति इति लिखन्ति। तत्र औचित्यं तथा नास्ति मम भाति। तत्र
प्रामाण्य सजातीय ज्ञानम अनभ्यास दशापन्न ज्ञानम इति उच्यते। अनभ्यास दशायाम इति उक्तम्। अनभ्यास अनभ्यास विशिष्ट ज्ञानम इति नोक्तम्। द्वितीय संशय एवं धर्मज्ञानं संशयोपत्तिः तदपि सोऽपि दोषः भवितुमर्हति, परन्तु प्रधानतया दोषः कः इति चेत् प्रथमक्षणे ज्ञानं जातं, द्वितीयक्षणे संशयः भवति इत्युक्तौ संशये कोटिद्वयस्य भानम् अपेक्षितं। संशये कोटिद्वयं च प्रायः उपनीततया आगच्छति। तत्र जनकरीये बाधस्वरूप निरूपणकाले प्रतिबन्धकभाव निरूपणकाले एवमेव निरूपितमस्ति। तत्र संशये कोटिद्वयमपि उपनीतमेव भवति। उभयत्रापि अपेक्षितं किल सन्निकर्षः अस्तु, परन्तु सन्निकर्षस्तु अस्तु नाम, परन्तु अत्र आनीयते किल सन्निकर्षस्तु भवत्येव। उपनिषद किमुतः इत्युक्तौ सन्निकर्षवशात् तत् न भासते। सन्निकर्षवशात् यदा धर्मी गृह्यते तदानीं तावत् अयं धर्मद्वयम् अस्ति किल कोटिद्वयं वस्तुगत्या विद्यमानं स्यादेव सत्यं, परन्तु वस्तुगत्या विद्यमानमपि मनसा गृहीतं तत्र आनीयते इत्येव स्वीक्रियते। अस्तु, इदानीं तद्विषये निर्णयः स एव ग्रन्थं पश्यन्तु। तत्र अस्माकं मुख्यः विषयः कः इति चेत् अनभ्यासदशायाम् इति तत्र लिखितमस्ति। अनभ्यासदशा प्रथमक्षणे द्वितीयक्षणे इत्युक्तौ सा सामग्री अस्माभिः कल्पनीया भवेत्। कोटिद्वयभासिका सामग्री कल्पनीया भवेत्। प्राचीनैः एवं व्याख्यातमस्ति अनवधृतप्रामाण्यसजातीय इति। अनन्तरम् अन्योपि दोषः अस्मिन् मते एवं व्याख्यानं क्रियते चेत् कश्चन पुरुषः अस्ति, तस्य जलज्ञानं जातं, सः तस्य प्रामाण्यविषये न चिन्तितवान् एव। किञ्चित् कालानन्तरं पुनः स्मरति, मम जलज्ञानं जातं किल, तद् किं प्रमावान् वा इति तदानीं संशयो भवति। अथवा न स्मरति, पुनः पश्यति। एवञ्च प्राथमिकज्ञाने द्वितीयक्षणः इति कथने प्रयोजनं किमपि नास्ति। एवमुच्यते यावत्पर्यन्तं प्रामाण्यं नावधृतं तावत्पर्यन्तं तद्ज्ञानम् अनभ्यासदशापन्नज्ञानम्। अत एव अनवधृतप्रामाण्यकं यद् ज्ञानं तत् सजातीयज्ञानं स्वीक्रियते। अस्तु, तस्मिन् समये अनभ्यासदशापन्नज्ञाने प्रामाण्यसंशयः भवति। तत्र हि यदि ज्ञानं जातं तदा त्वन्मते प्रामाण्यं ज्ञातमेवेति कथं संशयः। यदि तु ज्ञानं न ज्ञातं तदा धर्मज्ञानाभावात् कथं संशयः। तस्मात् ज्ञाने प्रामाण्यम् अनुमेयं। तथा हि इदं ज्ञानं प्रमासंवादि प्रवृत्तिजनकत्वात् यन्नैवं तन्नैवं यथा अप्रमा इति एतावत्पर्यन्तं मया उक्तमिति मन्ये। इतः परं प्रवृत्तिमादाय एव सर्वत्र प्रामाण्यं निरूपणीयमिति निर्बन्धः नास्ति। प्रवृत्तिं प्रति इष्टसाधनता ज्ञानं कारणम्। इष्टसाधनता ज्ञाने प्रमात्वम् एवं रीत्या वक्तुं शक्यते। सर्वत्र ज्ञाने प्रामाण्यं वक्तव्यं किल, तदर्थं प्रकारान्तरम् आश्रयते। इदं पृथिवीत्वप्रकारकं ज्ञानं प्रमा गन्धवती पृथिवीत्वप्रकारकत्वात्। व्याप्यवती व्यापकप्रकारकत्वं यत्र यत्र अस्ति तत्र व्यापकवती व्यापकप्रकारकत्वम् अस्ति इति नियमः दिनकरीये उक्तः। व्याप्यवती गन्धः व्याप्यो वा पृथिवी गन्धवत्वात्। व्याप्यवती गन्धवती पृथिवीत्वप्रकारकत्वं यत्र अस्ति तत्र पृथिवीत्ववती पृथिवीत्वप्रकारकत्वम् अस्ति।
इति अनुमानम् अत्र विवक्षितमस्ति। एवं जलत्वप्रकारकज्ञानं प्रमाणं स्नेहवती जलत्वप्रकारकत्वात् इत्युक्तमस्ति। पक्षधर्मता निश्चयः तदेव वदति अत्र। न च हेतुज्ञानं कथं जातमिति वाच्यं। हेतुज्ञानं स्नेहवती जलत्वप्रकारकत्वं हेतुः किल, तत् कथं ज्ञातं, तत् कथं जातं वा, तद् ज्ञानं कथं जातं चेत् स्वतो ग्राह्यत्वात्। स्वतो ग्राह्यत्वं नाम अग्रिमग्रन्थेन तदपि विशदीक्रियते। किम् उक्तं? स्नेहवती जलत्वप्रकारकत्वरूपहेतुः कथं ज्ञातः इति चेत् स्वतः ज्ञातः। स्वतः ज्ञातो नाम तदर्थं तु ज्ञानान्तरं नापेक्षितम्। पक्षज्ञानकालेन स्वतः न पक्षज्ञानकालेन तस्य ज्ञानान्तरं नापेक्षितं। स्नेहवती यदा स्नेहवत्वे एवं तथा न संशयः न भवति। अत्र किं भवति, स्नेहवती तत्र स्नेहः अस्ति इति ज्ञातं, स्नेहः अस्ति इति प्रमाणान्तरेण ज्ञातं। तत्र इदं जलमिति ज्ञानं जातं, तदनीं जलत्वप्रकारकत्वं ज्ञातमेव। इदं जलम् इति ज्ञानं यदा विषयीक्रियते, यदा विषयीक्रियते अन्येन ज्ञानेन, तदानीं जलत्वप्रकारकत्वं ज्ञातं। स्नेहोऽपि ज्ञातः। कः अंशः न ज्ञातः इति चेत् वदति, प्रमात्वं तु एतदपेक्षया अतिरिक्तं किञ्चित् अस्ति। किं नाम प्रमात्वं इति चेत्, न च तत्र गन्धग्रहेण गन्धवद्विशेषकत्वस्यापि सुग्रहत्वात्। सम्यक् लिखति। तत्र तु पृथिवी इति ज्ञानं, तस्मिन् ज्ञाने अन्येन ज्ञानेन गृहीते पृथिवीत्वप्रकारकत्वमपि गृह्यते। तस्यां पृथिव्यां यदा गन्धो गृहीतः तदानीं पृथिवीत्वप्रकारकज्ञानं गन्धवद्विशेषकम् इत्यपि ज्ञातं। तदर्थम् अन्याश्रयणं न कर्तव्यम्। तत्प्रकारकत्वावच्छिन्न तद्वद्विशेषकत्वं परं न गृह्यते संशयानुरोधात्। तत्र तत्प्रकारकत्वावच्छिन्न तद्वद्विशेषकत्वं नाम तद्वति तत्प्रकारकत्वं प्रमात्वं। तद्वति इति सप्तम्याः विशेष्यत्वम् अर्थः। तद्वन्निष्ठविशेष्यता, तद्वन्निष्ठविशेष्यता निरूपकं तत्प्रकारकं ज्ञानं भवति। तत्र एकत्र वर्तमानयोः धर्मयोः अवच्छेदकभावः, एकत्र वर्तमानयोः धर्मयोः अवच्छेदकभावः, तद्वद्विशेषकत्वावच्छिन्न तत्प्रकारकत्वं, तदेव प्रमात्वं। तत्र एकत्र वर्तमानयोः धर्मयोः अवच्छेदकभावः इति तु सामान्यतः नास्ति। घटे द्रव्यत्वमस्ति, घटत्वमस्ति, अवच्छेदकभावः तथा नास्ति। अवच्छेदकभावः तत्र किं भवति, ससम्बन्धिकस्थले एव, ससम्बन्धिकधर्मयोरेव तथा भवति। ससम्बन्धिकधर्मयोः निरूप्यनिरूपकभावः अवच्छेद्यावच्छेदकभावश्च वर्तते। ससम्बन्धिकत्वं नाम नियताकाङ्क्षा उत्थापकत्वं। नियताकाङ्क्षा उत्थापकयोः भिन्ननिष्ठयोः धर्मयोः निरूप्यनिरूपकभावः, समानाधिकरणयोः तयोः धर्मयोः अवच्छेद्यावच्छेदकः। एवञ्च द्रव्यत्वघटत्वयोः अवच्छेद्यावच्छेदकभावः नास्ति इति तत्र एतदेव तत्र मुक्तावल्याम् उक्तमस्ति। अत्र कञ्चन विषयं 315
अत्र कञ्चन विषयम् उक्त्वा विरमामि अहं। तत्र नैयायिकमते कश्चन प्रश्नः भवति इति मया उक्तं किल, तत्र अनवस्था भवति इति कश्चन प्रश्नः क्रियते। अनवस्था द्विविधा, कार्यमुखी कारणमुखी। अनुमानेन प्रमात्वं गृह्यते, अनुमानेन प्रमात्वं गृह्यते। इयम् अनुमितिः अस्ति किल, प्रमात्वविषयक अनुमितिः, सा प्रमा वा न वा? तदर्थं प्रमात्वनिरूपणार्थम् अनुमितिनिष्ठ, प्रमात्वनिरूपणार्थम् अन्या अनुमितिः अपेक्षिता। तदनुमितिनिष्ठ प्रमात्वनिरूपणार्थम् अन्या अनुमितिः अपेक्षिता इति रीत्या अनवस्था। इयम् अनवस्था फलमुखी अनवस्था इत्युच्यते। अन्या अनवस्था भवति कारणमुखी अनवस्था। परामर्शेन किल अनुमितिः जायते, परामर्शेन अनुमितिः जायते, तस्मिन् परामर्शे प्रमात्वं निश्चेतव्यं। तदर्थम् अन्यः परामर्शः, अयं परामर्शः प्रमा सफलप्रवृत्तिजनकत्वादिवत् किमपि तत्र सफलप्रवृत्तिजनकत्वसजातीयहेतोः किमपि वक्तव्यम्। एवं रीत्या उच्यते चेत् अनवस्था भवति। एवं सजातीयत्वमे हेतु कृतमस्ति अत्रापि, तत् सजातीयत्वात् इति वक्तव्यम्। सफलप्रवृत्तिजनकत्वसजातीयत्वादिति तत्र वक्तुं शक्यते, परामर्शेपि तथा वक्तुं शक्यते। अथवा प्रमात्वसजातीयत्वात् एवं तद् परामर्शस्य प्रमात्वं कथम् इति चेत्, परामर्शस्य प्रमात्वं कथम् इति चेत् तदेव तत्र एवं वा, अथवा तत्र प्रमात्मक अनुमितिजनकत्वात् अनुमितिः भ्रमात्मकपरामर्शेन प्रमात्मक अनुमितिर्भवति वा? भवति वा? कुत्र भवति? धूलीपटले धूमत्वज्ञानेन भवति इति। अस्तु, तत्र केनापि हेतुना तत्र परामर्शेपि प्रमात्वम् अनुमातव्यम्। अतः मया सुलभतया उक्तमस्ति साजात्यात्। एवं कारणमुखी अनवस्था, फलमुखी अनवस्था इति अनवस्थाद्वयं तत्र आपादितम्। उदयनाचार्यैः उक्तं समाधानं प्रामाण्यस्य अवश्यज्ञेयत्व अनभ्युपगमात्। प्रामाण्यम् अवश्यं ज्ञेयमिति निर्बन्धः अस्ति वा? केषाञ्चित् तथा भवति, एकवारं कश्चन विषयः ज्ञातश्चेत् पुनः पृच्छन्ति इदं सत्यं वा इति पृच्छन्ति, कस्यचित् सविधे गत्वा पृच्छन्ति इदं सत्यमेव इति सः वदति। अन्यस्य सविधे गत्वा अयं सत्यम् इत्युक्तवान् किल, इदं सत्यं वा इति पृच्छन्ति वा? जनाः तथा सन्ति, मया दृष्टाः। भवद्भिः न दृष्टाः चेत् भवन्तोपि तादृशजनान् अन्विष्य पश्यन्तु, न तथा जनाः भवन्ति। परन्तु अवश्यज्ञेयत्व अनभ्युपगमात् तथा तु सर्वत्र न भवति किल। प्रामाण्यम् अवश्यं ज्ञातव्यम् इति निर्बन्धः नास्ति। अयम् एकः विषयः। तदेव अप्रामाण्यज्ञान अनास्कन्दितत्वम् अस्ति अलम्। अस्माकं सर्वापि तदेव मया वक्तुम् आरब्धमस्ति। तत्र मीमांसकाः वदन्ति प्रमात्वनिश्चये सत्येव अर्थनिश्चयः प्रवृत्तिं जनयति इति तेषां मतम्। एवं प्रमात्वनिश्चयः अस्ति चेदेव प्रवृत्तिर्भवति इति मीमांसकानां मतं। तत्र एते वदन्ति प्रमात्वनिश्चयः नापेक्षितः, अप्रामाण्यज्ञान अनास्कन्दितत्वम् अस्ति चेत् प्रवृत्तिः भवत्येव इति। परन्तु निष्कम्पप्रवृत्तिः इति काचन प्रवृत्तिः, निष्कम्पप्रवृत्तिर्नाम निष्कम्पत्वं धर्मविशेषः। तत्र तु तत्र निश्चलतया तद् प्रवर्तते, अन्यत्र तत्र तु संशयं विना प्रवर्तते, दृढतया प्रवृत्तिर्भवति। तां प्रवृत्तिं प्रति किमपेक्षितं? तत्र प्रमात्वनिश्चयः अपेक्षितः इति रीत्या
नैयायिकानां मतस्य उत्पादनं वर्तते। इदानीमेव मया समापितमस्ति निमेषद्वयात् पूर्वमेव। भवन्तः प्रश्नान् कुर्वन्ति चेत् कुर्वन्तु किञ्चित् कालं। उत्पत्तौ स्वतस्त्वम् इत्यपि अस्ति। अनन्तरम् एतत् सम्बन्धिविषयान्तरं वर्तते प्राभाकरं मतं तत् प्राभाकरैः उक्तमस्ति अन्यथाख्यातिरेव न स्वीकृता तद्वदि तत्प्रकारकः अनुभवः यथार्थः इति लक्षणमेव अयुक्तम् अनुभवः प्रमा इत्येव उच्यतां तद्वदि तत्प्रकारकत्वं वस्तुतः अनुभवः प्रमा इत्यपि न प्रमाशब्दस्य तेषां मते संवादिप्रवृत्तिजनकः अनुभवः इत्यर्थः विसंवादिप्रवृत्तिजनकः अनुभवः भ्रान्तिः इत्येषां व्यवहारः प्रवृत्तावेव याथार्थ्यम् अयाथार्थ्यञ्च वर्तते सर्वाणि ज्ञानानि यथार्थानि इति तेषां मतं तत्र उत्पत्तौ स्वतस्थविषये किञ्चित् वदामि ज्ञानं जायते चेत् ज्ञानस्य सामान्यतः सामग्री अपेक्षिता तदपेक्षया अतिरिक्तसामग्री नापेक्षिता चेत् ज्ञानं क्रमैव जायते पुनः वदामि ज्ञानं प्रमा जायते कथं प्रमा जायते ज्ञानस्य उत्पत्तौ यावान् कारणसमुदायः अपेक्षितः तदपेक्षया अतिरिक्तः कारणविशेषः नापेक्षितः इत्येव उत्पत्तौ स्वतस्त्वम् इत्यस्य अर्थः नैयायिकमते किम् उच्यते ज्ञानस्य उत्पत्त्यर्थं यावान् कारणसमुदायः अपेक्षितः तदपेक्षया अतिरिक्तः गुणः इति किञ्चित् कारणम् अपेक्षितं गुणः इति किञ्चित् कारणम् अपेक्षितं गुणस्तु ज्ञानसामान्यकारणेन भवति एवं न गुणः तावत् गुणः प्रमात्वं प्रति गुणः प्रयोजकः ज्ञानसामान्यसामग्री नाम आत्ममनस्संयोगः इत्यादिः तेनैव जायमानं ज्ञानं प्रमारूपं जायते इति मीमांसकानां मतं नैयायिकानां मते तु ज्ञानसामान्यसामग्री घटकः गुणः ज्ञानस्य प्रमात्वे प्रयोजकः इति स्वीक्रियते तत्र ज्ञानस्य अप्रमात्वे तु मतद्वयेपि दोषः प्रयोजकः ज्ञानसामान्यसामग्र्याम् अनन्तर्गतः दोषः यदि सामग्र्याम् अनुप्रविष्टः तदानीं जायमानं ज्ञानम् अप्रमा भवति इति मीमांसकैरपि स्वीक्रियते नैयायिकैरपि स्वीक्रियते एवं मतभेदः वर्तते किमर्थम् अयं मतभेदः आगतः इति चेत् वेदस्य प्रामाण्यकथनकाले अयं विचारः अपेक्षितः वेदः प्रमाणं सर्वात्मना वेदः प्रमाणं तत्र वेदस्य अपौरुषेयत्वं स्वीक्रियते अतः पुरुषस्य गुणः तत्र शब्दस्य प्रामाण्यं वक्तव्यं चेत् पुरुषस्य आप्तत्वम् अपेक्षितम् आप्तिर्नामकं चेत् साक्षात्करणमस्य आप्तिः साक्षात्करणम् अस्य आप्तिः न्यायभाष्यं तत्र आप्ताः खलु यथा साक्षात्कृतधर्माणः यथाभूतार्थचिख्यापैषया आप्तः खलु साक्षात्कृतधर्म धर्माणः इति मया पठितं धर्म यथाभूतार्थचिख्यापैषया प्रयुक्तः उपदेष्टा इति आप्तोपदेशशब्दः इति सूत्रव्याख्याने वर्तते एवञ्च तादृशः आप्तः तादृशम् आप्तत्वं वेदे न लभ्यते अपौरुषेयत्वात् वेदस्य अतः प्रामाण्यं स्वतः सर्वप्रमाणानां प्रामाण्यमिति गृह्यताम् इति तेषां मतमस्ति अस्तु एतावत् अलं वा इतोपि वक्तव्यं चेत् वदामि अहं जानामि तत्र तु कुतः इतः परं अत्र अन्यः विषयः तद् उत्पत्तौ स्वतस्त्वम् अस्ति किल तद्विषये वदामि तत्र तदुपरि प्रश्नः क्रियते
प्रमा स्वतः उत्पद्यते इति भवन्तः वदन्ति किल। तत्र दोषाभावः प्रयोजकः भवतु, दोषाभावः प्रयोजकः भवतु, गुणः किमर्थं प्रयोजकः इति स्वीक्रियते इति तत्र नैयायिकान् प्रति मीमांसकाः पृच्छन्ति। दोषाभावः प्रयोजकः भवतु, तथा सति मीमांसकानामपि औचित्यं भवति। गुणः तेषां मते उपपादयितुं न शक्यते, दोषाभावः उपपादयितुं शक्यते। लोके प्रसिद्धाः ये दोषाः, लोके मनुष्ये प्रसिद्धाः के दोषाः भवन्ति? आलस्यं, विप्रलिप्सा, अज्ञानम्, एते दोषाः भवन्ति। नद्यास्तीरे पञ्चफलानि सन्ति इति वाक्यं तद् कदाचित् सत्यं भवति, कदाचित् विदथमपि भवति। नद्याः तीरे पञ्चफलानि सन्ति, तद्वाक्यं सर्वदा सत्यं भवति इति न। कुतः? पुरुषस्य विप्रलम्भकत्वे, पुरुषस्य अज्ञानित्वे एवं भवति। वेदे तथा नास्ति। अतः दोषाभावः, लोके प्रसिद्धाः दोषाः वेदे न सन्ति इति वक्तुं शक्यते किल इति पुनः प्रश्नः। तत्र नैयायिकाः वदन्ति गुणो वा हेतुः, दोषाभावो वा हेतुरित्यत्र किं विनिगमकमस्ति, किं विनिगमकमस्ति इति तेषां प्रश्नः वर्तते। तत्र अनुमानम् एकम् उदयनाचार्यैः उक्तमस्ति, प्रमा ज्ञानहेत्वतिरिक्तहेत्वधीना कार्यत्वे सति तद्विशेषत्वात्। प्रमा ज्ञान हेतु अतिरिक्त हेत्वधीना। ज्ञान हेतु नाम ज्ञान सामान्य हेतु, तद अतिरिक्त हेतु गुणः तदधीना तत्प्रयोज्य ज्ञानत्वे सति कार्यत्वे सति तद्विशेषत्वात्। कार्यत्वे सति तद्विशेषं, यद्यत् कार्यम् अथ च तद्विशेषरूपं भवति, तत् कार्यत्वे सति तद्विशेषत्वात् इत्यस्ति किल। कार्यविशेषः भवति अथवा ज्ञानविशेषः इति। अप्रमावत्, कार्यत्वे सति तद्विशेषत्वात् ज्ञानविशेषत्वात्। दृष्टान्तः कः? अप्रमावत् इति दृष्टान्तः कथितः वर्तते। एवं तत्र ज्ञानस्य स्वतो ज्ञानस्य प्रमात्वं स्वतो ग्राह्यमिति मीमांसकमतस्य निराकरणं कृतमस्ति। अत्र स्वतो परतो ग्राह्यत्वविषये कश्चन अंशः त्यक्तः मया। तद्वति तत्प्रकारकत्वम् अनुव्यवसायेन गृह्यते किल। तर्हि प्रमात्वं कुतः न गृह्यते इति चेत् तत्र अवच्छेद्य अवच्छेदकभावः न गृह्यते इत्युक्तम्। अवच्छेद्य अवच्छेदकभावः कुतः न गृह्यते? प्रकारोऽपि गृह्यते, विशेष्यमपि गृह्यते। तद्वद्विशेषकत्व अवच्छिन्न तत्प्रकारकत्वम् इत्यत्र अवच्छिन्नत्वांशः कुतो न गृह्यते चेत् पश्यन्तु, मनसा ज्ञानं गृह्यते, मनसा घटः गृह्यते वा? व्यवसायेन उपनीतः घटः गृह्यते। मनसः बहिः स्वातन्त्र्यं नास्ति। स्वातन्त्र्यं नास्ति इत्यस्य कोऽर्थः? मनः ज्ञानद्वारेण बाह्यपदार्थान् गृह्णीयात्, स्वतः साक्षात् न गृह्णाति मनः। तर्हि कश्चन सम्बन्धः वक्तव्यः, सन्निकर्षः वक्तव्यः। सन्निकर्षः कः इति चेत् ज्ञानेन साकं मनसः सन्निकर्षः, संयुक्तसमवायः। ज्ञानविषयाणां सम्बन्धस्तु उपनयः, ज्ञानलक्षणः सन्निकर्षः। ज्ञानलक्षणः सन्निकर्षः अनुव्यवसायस्थले स्वीक्रियते, अन्यत्रापि स्वीक्रियते।
परन्तु अवच्छेद्यवच्छेदकभावः अस्ति किल तस्य सन्निकर्षः नास्ति इति प्रभाकारैः लिखितम्। अयम् अवच्छेद्यवच्छेदकभावः केन सन्निकर्षेण अत्र भासते इति वक्तुं न शक्यते इति। तत्र प्रश्नः भवति, भो उपनीततया सर्वं भासते चेत् इदं कुतः अवच्छिन्नत्वं न भासते इति। अयम् अपूर्वः विषयः। तत्र समाधानम् एवं भवति, इदम् अवच्छिन्नत्वम् उपनीततया अपि न भासते। उपनीतं किं भवति? उपनीतं नाम किं? स्मृतिस्थम् इत्यर्थः। स्मृतिस्थं एवं वदामि वा? उपनीतं नाम उपनयनं जातम् इति कदाचित् चिन्तयन्ति बहवः। उपनयनं कश्चन सभायां पुस्तकं द्रष्टुं गतवान्, मम उपनयनं नास्ति इत्युक्तवान्। उपनयनं नास्ति, उपनयनम् इदम् उपनयनं नास्ति इत्युक्तम्। उपनयनमेव नास्ति वा इति। अत्र उपनयः इत्यस्य अर्थः, कश्चन जनः चन्दनं दृष्टवान्। समय पर बुला के चाहिए, मारवाड़ को चाहिए, सब चाहिए।